ॐ श्रीगुरुभ्यो नमः। శ్రీమద్భగవద్గీత 13వ అధ్యాయం క్షేత్ర క్షేత్రజ్ఞ విభాగ యోగం 7వ శ్లోకము. ఇచ్ఛా ద్వేషః సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం. ఇచ్ఛ, ద్వేషము, సంతోషము మరియు దుఃఖము, స్థూల శరీరము, చైతన్యము, మనోబలము ఇవన్నీ కలిపి క్షేత్రము మరియు దాని మార్పులు అనబడుతాయి. ఇచ్ఛా, इच्छा, ద్వేషః, द्वेषः, సుఖం, सुखं, దుఃఖం. दुःखम्। ఇచ్ఛా ద్వేషः సుఖం దుఃఖం। इच्छा, द्वेषः, सुखं, दुःखम्। సంఘాతశ్చేతనా, सङ्घातश्चेतना, ధృతిః, धृतिः। సంఘాతశ్చేతనా ధృతిః। सङ्घातश्चेतना धृतिः। ఇచ్ఛా ద్వేషः సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః। इच्छा, द्वेषः, सुखं, दुःखं, सङ्घातश्चेतना धृतिः। ఏతత్ క్షేత్రం, एतत् क्षेत्रं, సమాసేన, समासेन। ఏతత్ క్షేత్రం సమాసేన। एतत् क्षेत्रं समासेन। సవికారముదాహృతం। सविकारमुदाहृतम्। సవికారముదాహృతం। सविकारमुदाहृतम्। ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। ఇచ్ఛా, इच्छा, ద్వేషః, द्वेषः, సుఖం, सुखं, దుఃఖం। दुःखम्। ఇచ్ఛా ద్వేషः సుఖం దుఃఖం। इच्छा, द्वेषः, सुखं, दुःखम्। సంఘాతశ్చేతనా, सङ्घातश्चेतना, ధృతిః, धृतिः। సంఘాతశ్చేతనా ధృతిః। सङ्घातश्चेतना धृतिः। ఇచ్ఛా ద్వేషः సుఖం దుఃఖం సంఘాతశ్చేతనా ధృతిః। इच्छा, द्वेषः, सुखं, दुःखं, सङ्घातश्चेतना धृतिः। ఏతత్ క్షేత్రం, एतत् क्षेत्रं, సమాసేన, समासेन। ఏతత్ క్షేత్రం సమాసేన। एतत् क्षेत्रं समासेन। సవికారముదాహృతం। सविकारमुदाहृतम्। సవికారముదాహృతం। सविकारमुदाहृतम्। ఏతత్ క్షేత్రం సమాసేన సవికారముదాహృతం। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। ఇచ్ఛా ద్వేషः సుఖం దుఃఖం। इच्छा, द्वेषः, सुखं, दुःखम्। సంఘాతశ్చేతనా ధృతిః। सङ्घातश्चेतना धृतिः। ఏతత్ క్షేత్రం సమాసేన। एतत् क्षेत्रं समासेन। సవికారముదాహృతం। सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखम्। इच्छा द्वेषः सुखं दुःखम्। सङ्घातश्चेतना धृतिः। सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन। एतत् क्षेत्रं समासेन। सविकारमुदाहृतम्। सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखम् सङ्घातश्चेतना धृतिः। इच्छा द्वेषः सुखं दुःखम् सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखम् सङ्घातश्चेतना धृतिः। इच्छा द्वेषः सुखं दुःखम् सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखम् सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखम् सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखम् सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखम् सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः। एतत् क्षेत्रं समासेन सविकारमुदाहृतम्। सर्वं श्रीकृष्णार्पणमस्तु।